श्रीमद्भागवत महापुराणं सप्तमस्कन्धे अथ पञ्चदशोऽध्यायः। नारद उवाच कर्मनिष्ठा द्विजा केचित् तपोनिष्ठा नृपापरे स्वाध्यायेन्ये प्रवचने ये केचिद् ज्ञानयोगयोः ज्ञाननिष्ठाय देहानि कव्यान्यनन्त्यमिच्छता दैवे च तदभावे स्यादितरेभ्यो यथार्हतः द्वौ दैवे पितृकार्ये च त्रिनेकैकमुभयत्र वा भुजयेत् सुसमृद्धोऽपि श्राद्धे कुर्यान्न विस्तरं देशकालोचित श्रद्धा द्रव्यपात्रार्हणानि च सम्यग् भवन्ति नैतानि विस्तरात् स्वजनार्पणात् देशे काले च सम्प्राप्ते मुन्यन्नं हरिदैवतं श्रद्धया विधिवत् पात्रे न्यस्तं कामधु गच्छयं देवर्षि पितृभूतेभ्य आत्मने स्वजनाय च अन्नं संविभजन् पश्येद् सर्वं तत्पुरुषात्मकं न दद्यादामिषं श्राद्धे न चाद्यात् धर्मतत्त्ववित् मुन्यन्नै स्यात्परा प्रीतिर्यथा न पशुहिंसया नैता दृशपरो धर्मो नृणां सद्धर्ममिच्छतां न्यासो दण्डस्य भूतेषु मनुवाक्कायजस्य य एके कर्ममयान् यज्ञान् ज्ञानिनो यज्ञवित्तमाः आत्मसंयमनेनिहा जुह्वति ज्ञानदि पिते द्रव्ययज्ञैर्यक्षमाणं दृष्ट्वा भूतानि बिभ्यति एष मा करुणो हन्या दत्तज्ञो ह्यसूत्रिभ्ध्रुवम् तस्माद् दैवोपपन्नेन मुन्यनेनापि धर्मवित् सन्तुष्टो हरः कुर्यान्नित्य नैमित्तिकी क्रियाः विधर्म परधर्मश्च आभास उपमा छलः अधर्म शाखा पञ्चमा धर्मज्ञो धर्मवत् त्यजेत् धर्मवादो विधर्म स्यात् परधर्मो न्यचोदितः उपधर्मस्तु पाखण्डो दम्भो वा शब्दभिच्छलः यस्त्वेच्छया कृतपुम्बे राभासो या श्रमात् पृथक् स्वभावविहितो धर्म कस्य निष्ठा प्रशान्तये धर्मार्थमपि निहित यात्रार्थं बाधनो धनम् अनिहानि अमानस्य महाहेरिव वृत्तिदा सन्तुष्टस्य निरीहस्य स्वात्मारामस्य यत् सुखं कुतस्तद्काम लोभेन धावतूर्थे हयादिशः सदा सन्तुष्टमानस सर्वसुखमयाशिषः शर्करा कण्टकादिभ्यो यथोपानतपदस्य शिवं सन्तुष्ट केन वा राजन् न वर्तेतापि वारिणा उपास्थ्य जैभ्य कार्पण्याद् गृहपालायते जनः असन्तुष्टस्य विप्रस्य तेजो विद्या तपो यशः स्रवन्तेन्द्रियलौल्येन ज्ञानं चैवावकीर्यते कामस्यान्तं च क्षुत्रेभ्यां क्रोधस्यैतद् फलोदयात् जनो याति न लोभस्य जित्वा भुक्त्वा दिशो भुवः पण्डिता बहवो राजन् बहुज्ञा संशयच्छिदः सदसस्पतयोऽप्येके असन्तोषात् पतन्त्यदः असंकल्पजैत् कामं क्रोधं कामविवर्जनात् अर्थानर्थेच्छया लोभं भयं तत्त्वावमर्शनात् अन्वेक्षिक्या शोकमोहो दम्भं महदुपासया योगान्तरायान् मौनेन हिंसां कायाद्यनिहया कृपया भूतजं दुःखं दैवं जह्यात् समाधिना आत्मजं योगवीर्येण निद्रां सत्त्वनिसेवया रजस्तमश्च सत्त्वेन सत्त्वं चूपशमेन
च तै एतत् सर्वं गुरु भक्त्या पुरुषो यञ्जसा जयेत् यस्य साक्षात् भगवती ज्ञानदीप प्रदे गुरो मर्त्या सद्धि श्रुतं तस्य सर्वं कुञ्जरशौचवत् ईशा वै भगवान् साक्षात् प्रधान पुरुषेश्वरः योगेश्वरैर् विमृग्याङ्घ्रिर्लोको यं मन्यते नरं षड्वर्ग संयमैकान्ता सर्वा नियमचूदना तदन्ता यदि नो योगा नावहेयो श्रमावयावहा यथा वार्तादयो ह्यर्था योगस्यार्थं न बिभ्रति अनर्थाय भवेयुस्ते पूर्तमिष्टं यथा सतः यच्चित्तविजये यत्त स्यान्निसङ्गो परिग्रह एको विवेक्ता शरणो भिक्षुर्भिक्षामितासनः देशे शुचौ समे राजन् संस्थाप्यासनमात्मनः स्थिरं समं सुखं तस्मिन्नासीतार्ज्वङ्गमिति प्राणापानौ सन्निरुध्यात् पुरकुम्भकरे चकै यावन् मनस्त्यजित् कामान् स्वनासाग्र निरीक्षणा यतु यतु निसरते मनकामहतं भ्रमात् ततस्तत उपाहृत्य हृदिरुन्ध्याच्छनैर्बुधः एवमभ्यसतश्चित्तं कालेनाल्पीयसा यति अनिशं तस्य निर्वाणं यात्यनिन्दनबह्निवत् कामादिभिर्नाविद्धं प्रशान्ताखिल वृत्तियत् चित्तं ब्रह्म सुखस्पृष्टं नैवोत्तिष्ठेत कर्हि चेत् य प्रव्रज्य गृहात् पूर्वं त्रिवर्गावपनात् पुनः यदि सेवेत तान् भिक्षु स वैवान्तस्य पत्रपः यै स्वेदेह स्मृतिनात्मा मर्त्यो विट् कृमिभस्मसात् त एनमात्मसात् कृत्वा श्लाघयन्ति ह्यसत्तमाः गृहस्थस्य गृहत्यागो व्रतत्यागो बटुरपि तपस्विनो ग्रामसेवा भिक्षुरिन्द्रियलुलता आश्रमापसदा येते खल्वाश्रम विडम्बका देव माया विमूढांस्ता नोपेक्षेतानुकं त्वया आत्मानं चेद् बीजानीयाद् परं ज्ञान धुताशयः किमिच्छन् कस्य वा हेतुर्देहं पुष्णातिलम्पटः आहु शरीरं रथमिन्द्रियाणि हयानभीषुन् मन इन्द्रियेशं वर्तमानि मात्राधिषणां ससूतं सत्वं बृहद् बन्धुरमीश सृष्टम् अक्षं दश प्राणमधर्मधर्मो चक्रेऽभिमानं रथिनं च जीवं धनुर्हितस्य प्रणवं पठन्ति सरं तु जीवं परमेव लक्ष्यं रागो द्वेषसलुभाश्च शोकमोहौ भयं मदः मानुसूया च माया हिंसा च मत्सरः रजप्रमादच्छुन्निद्रा सत्रवत् स्वीवमादयः रजस्तम प्रकृतय सत्त्वप्रकृतय क्वचित् यावन्रेकाय रथमात्म वसूपकल्पं धत्ते गरिष्ठचरणार् चनया निशातं ज्ञानासिमच्युतबलो दस्तशत्रु स्वराज्यतुष्ट उपशान्त इदं विजयात् नो चेत् प्रमत्त मसदेन्द्रियवाजिसूता नित्योत्पथं विषयदस्युषु निक्षिपन्ति ते दस्यव सहाय सूत मुमं तमोन्धे संसारकूप उरुमृत्युभये क्षिपन्ति प्रवृत्तं च निवृत्तं च द्विविधं कर्म वैदिकम् आवर्तेत प्रवृत्तेन निवृत्तेन श्रुते मृतं
हिंस्रं द्रव्यमयं काम्यमग्निहोत्रद्य शान्तिदं दर्शश्च पूर्णमासश्च चातुर्मास्यं पशुसुतः एतदृष्टं प्रवृत्ताख्यं योतं प्रहूतमेव च पूर्तं सुरालया रामकूपा जिव्यादिलक्षणं द्रव्यसूक्ष्मविपाकश्च धूमो रात्रिरपक्षय अयनं दक्षिणं सुमो दर्श ओखादि विरुद अन्नमृत इति स्मेष पितृयानं पुनर्भव एकैकस्येनानुपूर्वं भूत्वा भूत्वेह जायते निषेकादिस्म सानन्ते संस्कारै संस्कृतो द्विजः इन्द्रियेषु क्रियाय ज्ञानदीपेषु जुह्वति इन्द्रियाणि मनोस्युर्मो वाचि वैकारिकं मनः वाचं वर्ण समाम्नाये तमोङ्कारे स्वरे न्यसेद ओङ्कारं बिन्दुनादितं तं तु प्राणे महत्त्वमुम् अग्निसूर्यो दिवा प्रावप्राण शुक्लो राकोत्तरं स्वराट् विश्वश्च तेजस प्राज्ञस्तुर्यात्मा समन्वयात् देवयानमिदं प्राहुर्भूत्वा भूत्वा नुपूर्वसा आत्मा याज्युपशान्तात्मा यात्मस्तु न निवर्तते य एते पितृदेवानामयने देवनिर्मिते शास्त्रेण चक्षुषा वेद जनस्तूपे न मुह्यते आदावन्ते जनानां सद्बहिरन्तपरावरं ज्ञानं ज्ञेयं वचुवाच्यं तमो ज्योतिस्त्वयं स्वयम् आवादितुभिः या भासु यथा वस्तुतया स्मृता दुर्घटत्वादिन्द्रियकं तद्वदर्थविकल्पितं चित्यादिनामीयार्थानां छायान कथमापि न संघातु विकारोऽपि न पृथङ् नान्वितो मृषा धावतु वयवित्वाच्च तन्मात्रा भवेर्विना न स्यूर्य सत्यवयविन् न्यसन्न वयभून् तथा स्यात् सादृश्य भ्रामस्तावद् विकल्पे सति वस्तुनः जाग्रत् स्वापो यथा स्वप्ने तथा विधि निषेधता भावाद्वैतं क्रियाद्वैतं द्रव्याद्वैतं यथात्मनः वर्तयन् स्वानुभूत्येह स्त्रीन् स्वप्नान्धोनुते मुनिः कार्यकारणवत् स्वैव कार्यकारणवत् स्वेच्छामर्शनं पटतन्तुवद् अवस्तुत्वाद्विकल्पस्य भावाद्वैतं तदुच्यते यद् ब्रह्मणि परे साक्षात् सर्वकर्मसमर्पणं मनुवाक्तनुभे पार्थ क्रियाद्वैतं तदुच्यते आत्मजाया सुतादीनामन्येषां स्वरदेहिनां यत् स्वार्थकामयोरैक्यं द्रव्याद्वैतं तदुच्यते यद् यस्य वाणी सिद्धं स्याद् येन यत्र यतु नृपास तेनेहित कर्माणि नरो नान्यैरनावधि एतैरन्यैश्च वेदोक्तैर्वर्तमान स्वकर्मभिः गृहेऽप्यस्य गतिं यायाद् राजंस्तद्भक्तिभाङ् नरः यथा यूयं नृपदेव दुस्त्यज ज्ञापद्गणादुत्तरतात्मनः प्रभो यद्पादपङ्के रुहसेवया भवा न हार्षिन्निर्जितं दिग्गज क्रतुन् नाहार्षिन्निर्जित दिग्गज क्रतून् अहं पुराभवं कश्चिद् गन्धर्व उपबर्हण नाम्नाति ते महाकल्पे गन्धर्वाणां सुसम्मतः रूप पेशलमाधुर्य सुगन्ध्य प्रियदर्शनः स्त्रीणां प्रियतमो नित्यं मत्तस्तु पुरुलम्पटः एकदा देवसत्रे तु गन्धर्वाप्सरसां गणाः उपहूता विश्वश्रीभिर्हरिगाथोपगायने
अहं च गायंस्तद्विद्वान् स्त्रीभिः परिवृतो गतः ज्ञात्वा विश्वसृजन् तन्मे हेलनं से पुरुजसा याहि त्वं शूद्रता मासु नष्ट श्रीकृतहेलन तावद्दास्यामहं यज्ञे तत्रापि ब्रह्मवादिनां शुश्रूषयानुसंगेण प्राप्तोऽहं ब्रह्मपुत्रतां धर्मस्ते गृहमेधियो वर्णित पापनाशना गृहस्थो येन पदवे मञ्जसा न्यासिनां याद यूयं नृलोके वद भूरिभागा लोकं पुनः मुनयोऽभियन्ति येषां गृहाणा वसतीति साक्षात् गूढं परं ब्रह्म मनुष्यलिङ्गं स वा अयं ब्रह्म माधवी मृग्यं कैवल्य निर्वाण सुखानुभूति प्रिय सूर्यदेवा खलु मातुलेय आत्मार्हणीयो विधिकृत गुरुश्च न यस्यं साक्षात् भव पद्मजा दिवे रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजिता प्रसीदतामेष स सात्वतं पदे श्रीशुक उवाच इति देवर्षिणा प्रोक्तं निशम्य भरतर्षभः पूजयामास सुप्रीतः कृष्णः स प्रेमविह्वलः कृष्णपार्था बुपामन्त्र्य पूजिता प्रययो मुनिः श्रुत्वा कृष्णं परं ब्रह्म पार्थ परमविस्मितः इति दाक्षायणीनां ते पृथग् वंशा प्रकृतितः देवासुर मनुष्याद्या लोका यत्र चराचराः इति श्रीमद्भागवते महापुराणे वैयासिक्यां अष्टादशसहस्र्यां परमहंस्यां संहितायां सप्तमस्कन्धे प्रह्लादानुचरिते युधिष्ठिर नारद संवादे सदाचार निर्णयो नाम पञ्चदशोत्सवः इति सप्तमस्कन्धः समाप्तः। हरि ओं तत्सत्। श्रीकृष्ण गोविन्द हरे मुरारे नाथ नारायण वासुदेव अनंत वैकुंठ मुकुंद कृष्ण गोविंद दामोदर माधवेति।